अपक्रामन्तभूताद्या सर्वे ते भुवि बालकाः सर्वेषां विरोधेन पूजाकर्म समारभेत् पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवी पवित्रं कुरु चासनं विद्यासनं समोपविश्यानन्तासनाय नमः योगासनाय नमः कूर्मासनाय नमः तन्मध्ये परमसुखासनाय नमः। ओम मुद्दीपश्चातवेदो भग्नं निरतिमुमावशोकुश्च मह्यमावह जीवनं च दशो दिशा दीपमहालक्ष्मीदेवताभ्यो नमो नमः। ओम श्री शारदाशंकरगुरुभ्यो नमो नमः। ओम आचम्य प्राणानायम्यास्तं प्रक्षाल्य केशवाय स्वाहा। नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः। प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता देवी गजचतः प्राणायामी योगहम्भुः। मपो ज्योतिरसोमृतं ब्रह्म भूर्भुवस्सुरं शुभाभ्यां शोभनमुहूर्त्याद्य ब्रह्मणः द्वितीयप्रहरार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे दण्डकारण्ये गोदावर्याः दक्षिणे तीरे शालिवाहनसिकबौद्धावतारे रामक्षेत्रे अस्मिन् वर्तमानव्यावहारिक चान्द्रमानेन पूर्वाधिषट्सहस्राणां श्रीमती विश्वावसुनाम संवत्सरे दक्षिणायने वर्ष ऋतौ भाद्रपदमासे कृष्णपक्षे पंचम्यायां वासरः वासरस्तु लक्ष्मीवासरुक्तायां भार्गवासरुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायां अस्यां शुभतिथौ म उपात्त समस्ततीर्थक्षय द्वारा श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं यावच्छक्ति ध्यानमावहनादि षोडशोपचार पूजां च करिष्ये। कलशाराधनाख्यं कर्म करिष्ये। कलशस्तमुखे विष्णुः कण्ठे रुद्रस्तमाश्रितः मूले तत्रस्थो ब्रह्मा मध्ये मातृणा स्मृताः कुक्षोजसागराः सर्वे सप्तद्वीपाः सुन्दरा ऋग्वेदो धजुर्वेदो सामवेदो यजुर्वेदः अङ्गैः सहिताः सर्वे कलशाम्बुसमाश्रिताः आयद्दे पूजार्थं तीर्थक्षयकारकाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी इति विख्याता पञ्चगङ्गा प्रकीर्तिताः आपो वा इदं सर्वं विश्वाभूतान्याव प्राणाव आपः पशव आपो नमापो अमृतमापः सम्राडापो विराडापः स्वराडापश्चन्दागुस्यापो ज्योतिगुस्यापो यजोगुस्यापसतमः सर्वा देवता आपो भूर्भुवस्रवों कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य देवम् आत्मानं च सम्प्रोक्ष्य शेषपुष्पं विसृज्य आदौ निर्विघ्नसिद्ध्यर्थं महागणपतिस्मरणाख्यं कर्म करिष्ये। नमो व्रातपते नमो गणपते नमः प्रमदपते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने सुभदताय श्रीवरदमूर्तये नमो नमः। श्रीमन्महागणाधिपतये नमः। मनसाभीष्टप्रार्थनानि समर्पयामि। ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाद्वै भव स्वमां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। घोरे एभ्यो दघोरे एभ्यो घोरघोरतरेभ्यः सर्वे एभ्य सर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। उग्रं वीरं महाविष्णुं जलं तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्यो नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात्। तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। देवकीसुत गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वमहं शरणं गतः। स्मृतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्।
आवाहितेभ्यः सर्वेभ्यो देवताभ्यो नमो नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि। पादारविन्दयोः पाद्यं समर्पयामि। हस्तारविन्दयोः अर्घ्यमर्घ्यं समर्पयामि। मुखे आचमनीं समर्पयामि। स्नानम् आपोहिष्टामयो भुवः तान ऊर्जतदातना महेरणाय चक्षते यो वस्तिवतमोरसस्य भाजयते हनः उषतीरेव मातरः तस्मा अरङ्गमाम्मो यस्य क्षयाय जिन्वथा आपोजनेताजनः शुद्धोदकस्नानं समर्पयामि। ॐ तच्छयोरावृणीमहे गातुयज्ञाय गातुयज्ञवतये दैवी स्वस्तिरस्तु नः स्वस्तिरमानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे सेञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो ऋत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यं उदामृतत्वस्यैशानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धौ दैत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वन्यक्रामतो शासनानशने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अत्यर्चित पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्मयुग्मशरद्दविः सप्तास्यासन् परिदयः त्रिसप्तसमितः कृताः देवा यद्यज्ञं तन्वानाः अवध्नन् पुरुषं पशुं तैयज्ञं बर्हिषि प्रोक्षण्ण पुरुषं जातमकृतः तेन देवा एजन्त साध्या ऋषयश्चये तस्माद्यज्ञात् सर्वौतः संवृतं वृषराज्यं पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्चये तस्माद्यज्ञात् सर्वौतः रजः सामानि जिग्निरे छन्दागुंसि जिग्निरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एकेच्छोभयादतः गावो हजिग्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यददुः कद्धाव्यकल्पयन् मुखं किमस्य गो बाहु का ऊरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तता पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विहुदन्निदास्ते धाता पुरस्ताद्यमुदा जिहार शक्रः प्रविद्वान् प्रतिसहस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सुचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्भूतः पृथिव्यरसाच्च विश्वकर्मणः समवर्तदादि तस्य त्वष्टा विततद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयन विद्यते येनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋजं ब्राह्मं जनयन्तः देवा अग्रे तब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्मसे ह्रीश्च ते लक्ष्मीश्च पत्न्युः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिन् अव्यात्तम् इष्टं मनिषाण अमुं
सर्वं मनीषाण ओम तच्छयोरावृणीमहे गाति यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं तन्नो अस्तु द्विपदे सेञ्चतुष्पदे ओम शांति शांति शांतिः। ओम श्रीं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वामृतमद्यामस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्तां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां विसज्वलन्तीं श्रियं लोके देवजुष्टामुदारां त्वां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेण सतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायां तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्तिपासामलां ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्निर्नुत मे गृहात् गन्धद्वारां दरादर्शां मृत्युपुष्टां करेशिनीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः कामाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्मालिनीम् आपसृजन्तस्निग्धानि चिक्लीतवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यःकरणीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं मनभगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम् यस्तुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशच्चञ्च श्रीकामत्सतं जपेद आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुतः ऋषयस्ते त्रयः पुत्रा स्वयं श्रीर्देवदेवता पद्मासने पद्मौरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी च गोधायी धनधायी महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं मस्तस्वाजामि गोरदं गजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निवर्णाभां श्रीमहालक्ष्मी उपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबतु रुद्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनि न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरिदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजानि ब्रह्मद्विषोजः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्त्वाद्बद्धं मयि सन्निधस्त्वा या सा पद्मासनस्था युगलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यै गजेन्द्रैर्मणिगणगचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्युक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तेवितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीवरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपाशमेति मुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां वदेहमम्बां जगदीश्वरीं तां
सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। ॐ ज्ञानिनामृतेतांसि देवी भगवते सा बलादाकृष्यमोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि भीतिमुदे जन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्थचित्ता। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते। रोगानशेषानपहंसतिष्ठा दुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां नैबन्धराणां त्वमाश्रिता ह्यां श्रयतां प्रयान्ति। सर्वबाधाप्रशमनं त्रैलोक्यशाकिरेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। ॐ जातवेदुषे सुनवामसोमराति यतो निदहाति वेदः स नः पर्ष्यति दुर्गान् विश्वानामेव सिन्धुं निरुतात्यग्निः। तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं करफलैर्सृष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातो कायतनयायशयोः। ईश्वारिणो दुर्गः जातवेदस्सिन्धुं ननावातिरुतातिपर्षि। अग्ने अत्रिमन्मनसा गृणानोऽस्माकं बोध्यवितातनूनां ऋतनाचिदगुं सहमानमुग्रमग्निगुं हुवेव परमात्मस्तात्। स नः पर्ष्यति दुर्गान् विश्वाक्षामद्देवो अतिदुरितात्यग्निः। रत्नोष्कमीड्यो अध्वरेषु तनाष्टहोतानव्यक्षसि स्वाञ्चाग्ने तनुं विप्रयस्मास्मभ्यञ्च सौभगमायजस्व। गोविर्जिष्ठमहितोर्षिक्तं तवेन्द्रविष्णोरनुसञ्चरेम। नाकस्य पृष्ठमभि संवसानो वैष्णवीं लोकहिमादयन्तां। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगुं हरतु मे पापं दूर्वादो स्वप्ननाशिनी। काण्डात् परोहन्ते परशः परि एवानो दूर्वे प्रतनो सहस्रेण शतेन च। या शतेन प्रतनोषि सहस्रेण विरोहसि तस्यास्ते देवीष्टके विधेमः हविषा वयम्। अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते सुन्दरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे। भूमिर्धेनुर्धरणी लोकधारिणी उद्धृता शिवराहेण कृष्णेन शतबाहुना। मृत्तिके हन मे पापं यन्मया दुष्कृतं कृतं। मृत्तिके ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता। मृत्तिके देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितं। मृत्तिके प्रतिष्ठिते सर्वं तन्मे निर्नुत। मृत्तिके तया हतेन पापेन गच्छामि परमाङ्गतिं। यत इन्द्रमयामहे ततो नो अभयं कृते। मघवञ्चग्दि तव तन्न उदये विद्विषो मृदो जहि। स्वस्ति दाभिषस्पतिर्वृत्रः मृदो वशे। वृषेन्द्रः पुरयेतु नः स्वस्तिधा अभयं करः। आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ आवाहयेभ्यः सर्वेभ्यो देवताभ्यो नमो नमः। शुद्धोदकस्नानं समर्पयामि। अभिवस्त्रयतु वस्त्रयुग्मम् अभिवस्त्रास्वदनान्यरशाभिधेनो सुतगा पूयमानः चन्द्रावर्तमेनो हिरण्याभ्यश्वनदनो देव सोम। वस्त्रार्थं पुष्पाणि समर्पयामि। आवरणार्थं पुष्पाणि समर्पयामि। हरिद्रादि कुङ्कुमचूर्णं समर्पयामि। अथ पुष्पैः अक्षतैः पूजयामि। सुमुखाय नमः। एकदन्ताय नमः। कपिलाय नमः। गजकर्णिकाय नमः। लम्बोदराय नमः। विकटाय नमः। विघ्नराजाय नमः। धूमकेतवे नमः। गणाध्यक्षाय नमः। पालचन्द्राय नमः। वक्रतुण्डाय नमः। शूर्पकर्णाय नमः। हेरम्बाय नमः। स्कन्दपूर्वजाय नमः। सर्वसिद्धिप्रदायकाय नमः। निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः।
सुवर्णाय नमः सुवर्णलिंगाय नमः दिव्याय नमः दिव्यलिंगाय नमः भवाय नमः भवलिंगाय नमः शर्वाय नमः शर्वलिंगाय नमः शिवाय नमः शिवलिंगाय नमः जलाय नमः जललिंगाय नमः आत्माय नमः आत्मलिंगाय नमः परमाय नमः परमलिंगाय नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः प्रकृत्यै नमः विकृत्यै नमः विद्याय नमः सर्वभूतहितप्रदाय नमः श्रद्धाय नमः विभूत्यै नमः सुरभ्ये नमः परमात्मिकाय नमः वाचे नमः करुणाय नमः धर्मनिलयाय नमः लोकमात्राय नमः पद्माक्षय नमः पद्मसुन्दर्यै नमः पद्मोद्भवाय नमः पद्ममुखे नमः पद्मनाभप्रियाय नमः पद्ममालाधराय नमः रमाय नमः देव्यै नमः पद्मिन्ये नमः पद्मगन्धिन्ये नमः सुप्रसन्नाय नमः प्रसादामुख्ये नमः प्रसिद्धाय नमः परमेश्वराय नमः इंदिराय नमः इंदुशीतलाय नमः आह्लादजनन्ये नमः पुष्टे नमः शिवाय नमः शिवकर्त्रे नमः सर्वोपद्रवारिण्ये नमः नवदुर्गाय नमः महाकाल्ये नमः ब्रह्म विष्णु शिवात्मकाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्ये नमो नमः नारायण नमः नारसिंहाय नमः महासिंहाय नमः दिव्यसिंहाय नमः हिरण्यकस्पोत्तमसिंहाय नमो नमः शिंशुमाराय नमः प्रह्लादपालकाय नमः श्री लक्ष्मी नृसिंहस्वामिने नमो नमः सुब्रह्मण्याय नमः कार्तिकेय नमः षण्मुखाय नमः पालनेत्रस्ताय नमः द्विषड्भुजाय नमः द्विषण्नेत्राय नमः शक्तिधराय नमः पिशिदाशप्रबन्धनाय नमः डम्बाय नमः परमाडम्बाय नमः महाडम्बाय नमः वल्लीपतये नमः देवसेनापतये नमः वल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामिने नमो नमः नानाविध परिमलपत्र पुष्पाणि समर्पयामि धूपमाग्रापयामि धूपदीपान्तरं मध्ये आचमनीयं समर्पयामि आचमनानन्तरं परिमलपत्रपुष्पाणि समर्पयामि नैवेद्यं कुर्यात् प्रोक्षापर्शिञ्च गायत्र्या प्रोक्षं भूर्भुवः स्वः प्राणाय स्वाहा वाणाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा आवाहितेभ्यः सर्वेभ्यो देवताभ्यो नमो नमः तथा कालसम्भविता कदलीफलनिवेदनानि समर्पयामि नैवेद्यानन्तरम् आचमनं समर्पयामि आचमनानन्तरं परिमलपत्रपुष्पाणि समर्पयामि प्राणाय स्वाहा वाणाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा आवाहितेभ्यः सर्वेभ्यो देवताभ्यो नमो नमः तथा कालसम्भविता कदलीफलनिवेदनानि समर्पयामि नैवेद्यानन्तरम् आचमनं समर्पयामि आचमनानन्तरं परिमलपत्रपुष्पाणि समर्पयामि उत्तरापोषणं समर्पयामि हस्तप्रक्षालनं समर्पयामि पादप्रक्षालनं समर्पयामि पुनराचमनीयं समर्पयामि पूगीफलताम्बूलं समर्पयामि हिरण्यगर्भाय नमः सुवर्णपुष्पदक्षिणानि समर्पयामि सर्वोपचारपूजान् समर्पयामि नीराजनं कुर्यात् सर्वार्थसाधिके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते सर्व कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते
नीराजनं दर्शयामि नीराजनं मध्ये आचमनीं समर्पयामि आचमनानन्तरं परिमलपत्र पुष्पाणि समर्पयामि